शुभंकरं सर्वेभ्यो नमो नमः। अद्य महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र व्यासायन ट्रस्ट परिचालितं श्री व्यास श्री सत ज्ञान दीप व्याख्यान माला कार्यक्रमस्य सभापतिः परम सम्माननीयाः आचार्याः हरे कृष्ण सत्पति महोदयाः, कार्यक्रमस्य अस्य प्रस्तावकाः आचार्याः प्रमोद चंद्र मिश्र वर्याः, कार्यक्रमस्य संयोजकाः आचार्याः प्रशांत कुमार महला महोदया तथा च कार्यक्रमस्य समन्वयकः डॉक्टर उद्वेशर षडंगी महोदयाः, अन्ये च बहवः विद्वांसः ऑनलाइन माध्यमेन संयुक्ता सदस्याश्च। अधुना अहं बौद्ध दर्शन संप्रदायानां वैशिष्ट्यं विषये यथामति किंचित् वदामि। भगवतः बुद्धस्य देशना त्रिस्पिटकेषु त्रिशयानेषु च विभक्ताः जाता। सुत्त विनय अभिधम्म पिटकाः सन्ति तथा च श्रावकयानं प्रत्येक बुद्धयानं बोधिसत्वयानं च सन्ति। श्रावकयानं प्रत्येक बुद्धयानं च हीनयानम् इति उच्यते। बोधिसत्वयानं महायानम् इति उच्यते। तत्र श्रावकयानस्य साधकः सुखमय संसारं दृष्ट्वा उद्विग्नं भूत्वा तत्क्षणं दुःखमय संसार सागरात् मुक्तेः इच्छा कुर्वन्ति, किन्तु तात्कालिक रूपेण समस्त प्राणिनां हितसुखाय सम्यक् संबुद्धत्वस्य प्राप्त्यर्थम् अभिलाषा न कुर्वन्ति। एतादृशा विनयो जनाः श्रावकयानिनः भवन्ति। अपरस्य प्रत्येक बुद्धयानस्य साधकस्य लक्ष्यं श्रावकयानस्य साधकस्य समानम् अस्ति। सः अपि स्वमुक्तेः अभिलाषा करोति, परन्तु श्रावकस्य अपेक्षा प्रत्येक बुद्धस्य ज्ञानं पुण्यसञ्चयं विस्तृतो भवति। बोधिसत्वयानस्य साधकः सर्वेषां सत्त्वानां हिताय सुखाय दूरीकरणाय च सम्यक् संबुद्धत्वस्य प्राप्त्यर्थम् अभिलषति। इदमेव बोधिसत्वयानस्य वैशिष्ट्यं वर्तते, महायानस्य वैशिष्ट्यं भवति। उद्देश्यस्य लक्ष्यस्य वा अतिव्यापकता अल्पव्यापकता एव महायान हीनयानयोः मध्ये भेदस्य आधारो वर्तते। अनेन धार्मिकदृष्ट्या हीनयानं महायानं भेदद्वयं वर्तते। दार्शनिकदृष्ट्या वैभाषिकः सौतान्त्रिकः योगाचारः माध्यमिकश्च चत्वारो भेदाः सन्ति। प्रायः मन्यते यत् वैभाषिक दर्शनं सौतान्त्रिक दर्शनं च हीनयानी दर्शनम् अस्ति, योगाचार दर्शनं माध्यमिक दर्शनं च महायानी दर्शनम्। इदानीं वैशेषिक दर्शन विषये वदामि। वैशेषिकानां त्रिपिटकं संस्कृत भाषायाम् आसीत्। एतेषाम् अभिधर्म पिटके 7 ग्रन्थाः आसन्। अधुना मूलरूपेण अनुपलब्धाः आंशिक रूपेण एव प्राप्यते। चीनी भाषायाम् इदानीमपि वैभाषिकानां त्रिपिटकानि प्राप्यते। 7 ग्रन्थाः अभिधर्म तत्र वैभाषिक त्रिपिटके ये अभिधर्म ग्रंथा सन्ति 7 ते ज्ञानप्रस्थानं, प्रकरणपादः, विज्ञानकायः, धर्मस्कन्धः, प्रज्ञप्तिशास्त्रं, धातुकायः, संगीतिपर्यायाश्च सन्ति। तत्र ज्ञानप्रस्थानस्य विभाषा नाम्नी टीका वर्तते। विभाषां प्रमाणत्वेन स्वीकरणात् वैभाषिक इति संप्रदायो वर्तते। वैभाषिकानाम् एकं प्रमुख केन्द्रं कश्मीर क्षेत्रे आसीत्। अतः
कश्मीर वैभाषिक इति अपि उच्यते। आचार्य वसुबंधु विरचितः अभिधर्म कोश ग्रंथः अत्यधिक प्रामाणिकः विस्तृतः ग्रंथो अस्ति। अयं ग्रंथः पूर्ण रूपेण उपलब्धो अस्ति। वैभाषिकाः बाह्यार्थवादिनः सन्ति। वैभाषिकाः बाह्य आंतरिकं च सर्वेषां पदार्थानां वस्तुसत्तां स्वीकुर्वन्ति। वैभाषिकाः परमाणूनां सत्तां स्वीकुर्वन्ति। यद्यपि परमाणूनां स्वरूपविषये अनेकविध मतभेदाः सन्ति। स्थविरवादी दार्शनिकाः आलयविज्ञानं न स्वीकुर्वन्ति। आलयविज्ञानस्य स्थाने भवाङ्गचित्तं स्वीकुर्वन्ति। भवाङ्ग एव समुद्रस्यैव आन्तरिकरूपेण प्रवहति। भवाङ्गेन चित्तेन एव कर्मफल पुनर्जन्मादि व्यवस्थाः स्वीकुर्वन्ति। भवाङ्गेन चित्तेन एव षड् प्रवृत्ति विज्ञानानां प्रवृत्ति भवति। तथा च प्रवृत्तो भूत्वा भवङ्ग चित्ते एव निरुद्धो अपि भवति। भवाङ्ग चित्तमेव कुशलाकुशल कर्माणां विपाकः अस्ति। आलय विज्ञान सदृशं भवाङ्ग चित्तमपि क्षणिकम् अस्ति। वैभाषिकाः आलय विज्ञानस्य सत्तां न स्वीकुर्वन्ति। एतेषां मते प्रत्यक्ष प्रमाणं त्रिविधमेव। इंद्रिय प्रत्यक्षं, मानस प्रत्यक्षं, योगी प्रत्यक्षं च। स्वसंवेदन प्रत्यक्षं न स्वीकुर्वन्ति। वैभाषिकाः सत्यद्वयस्य संवृत्ति सत्य परमार्थ सत्यो व्यवस्था कुर्वन्ति। एवं प्रकारेण वैभाषिक दार्शनिकाः बाह्याभ्यन्तर सकल धर्माणां स्वतंत्र अस्तित्वं स्वीकुर्वन्ति। तेषां मतानुसारं जगतः बाह्य वस्तूनाम् अभावः कथमपि न कर्तुं शक्यते। यानि वस्तूनि आदाय अस्माकं जीवनम् अस्ति तेषां सत्ता स्वयमेव स्फुटः। इत्थं बाह्यार्थं प्रत्यक्ष रूपेण तथ्यानुगामी बौद्धानां प्रथमो संप्रदायः यः वैभाषिकः इति कथ्यते। प्रमुख आचार्याः सन्ति भदन्त धर्मत्रात, भदन्त घोषकः, भदन्त वसुमित्रः, भदन्त बुद्धदेवः, आर कात्यायनी पुत्रः, देवशर्मा, सारिपुत्र इत्यादि वैभाषिक संप्रदायस्य प्रमुख आचार्याः सन्ति। द्वितीयः दर्शन संप्रदायः सौतांत्रिक दर्शनम् अस्ति। सौतांत्रिक दर्शनस्य प्रादुर्भावः भगवतः बुद्धस्य महापरिनिर्वाणस्य अनन्तरं द्वितीयशतके अभवत्। सूत्रपिटकस्य सर्वाधिकं प्रामाण्यं स्वीकुर्वन्ति ते सौतांत्रिकाः। भगवता बुद्धेन येन वचनेन जगतः हित संपादितं तद वचनम एव सूत्रम। आचार्य यशोमित्रेण अभिधर्म कोश भाष्य टीकायां सौतांत्रिक शब्दस्य व्युत्पत्तौ लिखितम् अस्ति। कः सौतांत्रिकः? सौतांत्रिकस्य अर्थः कः? ये सूत्र प्रामाणिकाः न तु शास्त्र प्रामाणिकाः ते सौतांत्रिकाः। अनेन वक्तुं शक्यते यत् सौतांत्रिकाः अभिधर्मपिटकं बुद्धवचनरूपेण न स्वीकुर्वन्ति यथा वैभाषिकाः स्वीकुर्वन्ति। सौतांत्रिकानां मते स्थविरवादीनाम् अभिधर्मपिटके धम्म संगणी विभंगादि सप्त ग्रंथाः सन्ति। सर्वास्तिवादीनाम् अभिधर्मपिटके अपि ज्ञान प्रस्थानादि सप्त ग्रंथाः सन्ति। एतेषां ग्रंथानां रचना प्रामाणिक पुरुषेण न कृता, अतः सूत्रपिटकं बुद्धवचनम् अभिधम्मपिटकं बुद्धवचनं नास्ति इति मन्यते। सामान्य रूपेण आचार्य कुमारलातः सौतांत्रिक दर्शनस्य प्रवर्तकः मन्यते, परंतु भोटदेशीय साक्ष्यानुसारं सौतांत्रिकानां
प्रथम आचार्य कश्मीरवासी महास्थिविर भदन्तासीत्। अन्येषु आचार्येषु श्रीलातः, वसुबन्धुः, आचार्य दिग्नागः, आचार्य शुभगुप्तः इत्यादयः सुप्रसिद्धाः आसन्। सौतान्त्रिकाः बाह्यार्थं स्वभावसत्तां च स्वीकुर्वन्ति। आचार्य शुभगुप्तेन बाह्यार्थ सिद्धि कारिका ग्रन्थे युक्तिपूर्वकं विज्ञानवादीनां खण्डनं कृत्वा बाह्यार्थस्य स्थापना कृता। बाह्यार्थं क्षणिकत्वेन भूते सति अनुमान प्रमाणेन स्वीकुर्वन्ति सौतान्त्रिकाः। वैभाषिकानुरूपं सौतान्त्रिकाः अपि आलय विज्ञानं न स्वीकुर्वन्ति। सौतान्त्रिकैः प्रत्यक्ष प्रमाणस्य चत्वारो भेदाः मन्यन्ते, अर्थात् स्वसंवेदनस्य सत्तां स्वीकुर्यन्ते। सौतान्त्रिक दर्शनस्य वैशिष्ट्यं केचन बिन्दु माध्यमेन ज्ञातुं शक्यते। सौतान्त्रिक दर्शनानुसारं क्षणभंग सिद्धि, सूत्र प्रामाण्यम, परमाणुवादः, सत द्रव्य सत प्रज्ञप्ति सत, ज्ञानस्य साकारता, कार्य कारणयो भिन्न कालिकता, प्रहाण प्रतिपत्तिश्च, ध्यानांगानां वैशिष्ट्यम, प्रमाणादि सम्यक ज्ञानम, बुद्ध बोधिसत्व, बुद्ध कायश्च इत्यादयः बिन्दवः ये स्वीकुर्वन्ति। अपरः दर्शनमस्ति योगाचारः। योगाचारः विज्ञानवादस्य अपरः नाम योगाचारः अस्ति। अस्य नामकरणस्य कारणम् असंगस्य योगाचार भूमिशास्त्रमस्ति। योगाभ्यासत्वात् एतान् योगाचारिणः कथयन्ति। योगस्य आचार्यस्य च उभयोः संयुताभ्यासत्वादपि योगाचार उच्यते। बलदेव उपाध्यायः आध्यात्मिक सिद्धान्तानां कारणात् विज्ञानवादं व्यावहारिक साधनात्मक धार्मिक दृष्ट्या योगाचारः कथ्यते। बाह्यार्थस्य शून्यत्वम् अंगीकारात् आंतरिक शून्य भावस्य च परिनियोगात् योगाचार नाम्ना कथ्यते। गोविंद चंद्र पांडे वर्याः योगाचारं विज्ञानवादस्य अंकुरोद्गम इति मन्यते। अस्य च कालः ख्रीष्टाब्दपूर्वं प्रथमतः तृतीय शताब्दी पर्यन्तं मन्यते। पंचम शताब्दी पर्यन्तं मैत्रेय असंग वसुबन्धूनां विज्ञानवादस्य परिणतिः योगाचारे भूता इति निगद्यते। विज्ञानवादस्य परिणतिः योगाचारे अभवत् इत्यस्य अवधारणा महायान सूत्रेषु प्राप्यते। योगाचारस्य प्रमुखानि त्रीणि सूत्राणि सन्ति: संधि निर्मोचन, लंकावतारः, घन व्यूहश्च। योगाचारी उभयोः सत्तयोः न विश्वासं कुर्वन्ति। एकोऽपि भूत भविष्य वर्तमानं सत्यं न मन्यन्ते। एषः कार्यकारणयोः श्रृंखला मन्यते। इदमपि आलय विज्ञानं कथ्यते। योगाचारस्य मूलाधारः प्रतीत समुत्पादमस्ति। अविद्यायाः कारणात् मानवीयं कर्म तस्य च अनुभवस्य संसारं प्राप्नोति। अतीत जीवनस्य संस्कारः पंचस्कन्धानां रूपे मातृगर्भात् उत्पद्यते। तदा च विज्ञानं चैतन्यं वा कथ्यते। पंचेन्द्रियाणां मनसः च व्यक्तावस्थायाः नाम एव रूपमस्ति। विज्ञानवादी विज्ञानं चित्तं वा सत् मन्यते, अन्यान् च असत् अवगम्यते। यतः चित्तेन जगतः सकलानां पदार्थानां प्रत्यक्षम् अनुभवन्ति। चित्तेन जगतः प्रवर्तनं जगतश्च निरोधो भवति। एषः वस्तूनि प्रतिक्षणं परिवर्तनशीलानि मन्यन्ते। यतः यदा वस्तुनः उत्पद्यते पश्चात् कार्यं कारणं च स्थिरं न भवितुं शक्नोति,
तदा ज्ञानं कथं संभाव्यते। अतएव किंचित सर्वकालिकं मंतुं भविष्यति। चित्तं सत् अवगम्यते। चित्तं मनः विज्ञप्तिः निर्वाणं धर्म धातु इत्यादिभिः नामभिः उच्यते। मनन क्रियया मनः चेतन क्रिया संपन्नत्वात् चित्तं वस्तूनां पदार्थानां च कारणात् विज्ञप्तिः विज्ञानं वा कथ्यते। विज्ञानस्य अवस्थायाः उपरान्तं प्राणिनः सांसारिक जीवनम् आरभ्यते। विज्ञानवादस्य दृष्टौ आलय विज्ञानं ग्राह्यं ग्राहकं च अस्ति। विज्ञानम् अवस्थायाः अनुसारम् अष्टधा अस्ति। पंचेन्द्रियाणां विज्ञानं, मनोविज्ञानं, संक्लिष्ट मनोविज्ञानं, आलय विज्ञानं च। विज्ञाने अहंकारस्य अस्तित्वभूतत्वात् निर्वाणस्य प्राप्ति न भवितुं शक्नोति। आलय विज्ञानं विषयाणां पवन सद्विद विज्ञानं च तरंगाणि मन्यते। विज्ञानवादिभिः पदार्थ द्विधा विभक्तः संस्कृतः असंस्कृतश्च। हेतु प्रत्यय जन्य पदार्थ संस्कृतः, हेतु प्रत्ययेन ऋतश्च सस्वभाव पदार्थ असंस्कृतः कथ्यते। असंस्कृत पदार्थेषु विकारः न भवति। इदं भूतकोटि अवमन्यते। भूतकोटेरर्थः सत्यवस्तुनः पर्यावसानम् अस्ति। विज्ञानवादी माध्यमिकानामेव द्विधा सत्तां स्वीकरोति, पारमार्थिकी सत्ता, व्यावहारिकी सत्ताश्च। लंकावतार सूत्रे बौद्धयोगः योगाचारस्य माध्यमिक तुलनायाम् अर्वाचीनः निगद्यते। आलयः मनः प्रवृत्तिभेदै विज्ञानं त्रिधा अवगम्यते। दार्शनिक सिद्धांत विषये स्वतांत्रिकानां मते बाह्यार्थस्य सत्ता ज्ञानेन अनुमेया अस्ति। प्रतीते कारणात् अर्थात ज्ञानेन विज्ञानवादी यत्र अग्रसरः अस्ति। यदि बाह्यार्थस्य सत्ता ज्ञानम् अवलंबिता अस्ति तर्हि ज्ञानमेव यथार्थ सत्ता अस्ति। विज्ञानं विज्ञप्ति वा एकमात्रं परमार्थो अस्ति। जगतः पदार्थः मायामरीचिका एव निस्वभावः स्वप्नवत् च निरूपाख्यो अस्ति। विश्लेषणेन कस्यचित् वस्तुनः रंगः आकारः रूक्षत्वं वा प्राप्यते। अनेन ऋतस्य कस्यचित् वस्तु स्वभावस्य परिचयं वयं न लभामहे। यतः यदि बाह्य पदार्थः अणुरूपः तर्हि तस्य ज्ञानं न भवितुं शक्नोति। यदि सः प्रविचय रूपो अस्ति तर्हि अनेक परमाणूनां संघातात् समुद्भूतः तस्य ज्ञानम् असंभवम् अस्ति। यतः अस्य प्रत्यंगस्य एककालिकं ज्ञानं संभवं न भवितुं शक्नोति। अतः सत्ता केवलम् एकस्यैव पदार्थस्य अस्ति। पदार्थ एव विज्ञानम् अस्ति। विज्ञानवादी विशुद्ध प्रत्ययवादी अस्ति। भौतिक पदार्थ नितराम् असिद्धो अस्ति। विज्ञानमेव बाह्य पदार्थस्य अभावो अपि सत्य पदार्थो अस्ति। इदं स्वसत्तार्थं किमपि अवलंबनं न वाञ्छति। अनेन विना एव इदं सिद्धम्। अतएव इदं निरालंबनवादी इति कथ्यते। अस्य दृष्टौ शून्यवादः हेयः अस्ति। यतः यदा प्रतिवादिनाम् अभिप्रायम् अवगम्य तस्य युक्ति खण्डयति तदा वयं शून्यवादं तिरस्कुर्मः। सत्तामीमांसा विषये योगाचार मते सत्ता माध्यमिकवत् द्विधा मन्यते। पारमार्थिकी व्यवहारिकी। व्यवहार्थ सत्तां द्वयो भागयो विभक्तं कुर्वन्ति। परिकल्पित सत्ता, परतंत्र सत्ता च। अद्वैत वेदांतीनाम् एव एषां कथनम् अस्ति यत् जगतः सकल व्यवहारः आरोपम् उपचारं वा अवलम्ब्यते। वस्तुनि अवस्तुनः आरोपः अध्यारोपः इति कथ्यते। यथा रज्जौ सर्पस्य आरोपः तत् वस्तु यस्मात् रज्जु घटयति सा निष्पन्न सत्ता अस्ति। अत्र सर्पस्य ज्ञानं निर्विकल्पं, रज्जोः सत्ता
च परतंत्र शब्देन अभिहितः भवति। लंकावतार सूत्रे त्रिविध सत्ता वर्तते उल्लिखितम् अस्ति। अत्र परमार्थ संवृत्त्यो भेदः दृश्यते। परमार्थ सत्यस्य संबंध अनेन ज्ञानेन भवति। अस्य नामांतरं भूतकोटिः अस्ति। संवृत्तिः तस्य प्रतिबिंब मात्रम् अस्ति। यस्य अर्थः बुद्धि अस्ति। या द्विधा उच्यते प्रविचय बुद्धि प्रतिष्ठापिका बुद्धि। प्रविचय बुद्धयाः पदार्थानां यथार्थ स्वरूपस्य ग्रहणं क्रियते। शून्यवादिनामेव बुद्धया विवेच्यमानानां स्वभावो नावधार्यते। तस्माद् अनभिलाप्यास्ते निस्वभावाश्च देशितः। वस्तु तत्त्वस्य इदं विवेचनं प्रविचय बुद्धे कार्यमस्ति। प्रतिष्ठापक बुद्धया भेद प्रपंच अभासितो भवति। अयं प्रतिष्ठापन व्यापार समारोपः इति कथ्यते। लक्षणम् इष्टं हेतुः भावश्च एषां चतुर्णाम् आरोपः भवति। यं लक्षणं भावः वा वस्तुनि स्वयं उपस्थितं न भवेत् तस्य कल्पनां प्रतिष्ठापनम् इति कथ्यते। लोक व्यवहारस्य मूले इदं सदा प्रवर्तते। अस्याः प्रतिष्ठापिका बुद्धेः अतिक्रमणं योगी जनस्य प्रधान कार्यमस्ति। परिकल्पित परतंत्र सत्यो परस्परं भेदः अस्ति। परतंत्र बाह्य सत्यं सापेक्षम् अस्ति। परिकल्पित सत्ता यस्मिन् वस्तुनः नाम अर्थ वा नाम्ना प्रयोगः वा संकल्पेन कुर्यात्। परतंत्र सत्ता इयं भ्रान्ते कारणम् अस्ति। एषा स्वयं न उत्पद्यते अपितु हेतु प्रत्ययात् उत्पद्यते। परिकल्पित लक्षणे ग्राह्य ग्राहक भावः स्पष्टतया उदयति। परं भेदस्य कल्पना नितान्त भ्रांतिः अस्ति। सा परतंत्र सत्ता यस्यां ग्राह्य ग्राहकयोः त्रिविध लक्षणानि कल्पनायाम् अवलम्ब्येयुः। ग्राहकस्य त्रिभेदमसंगः स्वीकरोति स्म। पदाभासः अर्थात् शब्दः, अर्थाभासः अर्थः, देहाभासः काय। ग्राहकस्यापि त्रिभेदाः सन्ति। मनः, उदग्रह, चक्षुर्विज्ञानादि पंचेन्द्रिय विज्ञानम विकल्पश्च। ग्राह्य ग्राहकयोः भेदाः त्रिभेदाः यस्याम् अवस्थायाम् उत्पद्यन्ते तस्याः अवस्थायाः सत्ता परतंत्र सत्ता इति कथ्यते। त्रिविधाभासो ग्राह्य ग्राहक लक्षणम् अभूत परिकल्पितो हि परतंत्रस्य लक्षणम्। ग्राह्य ग्राहक भावौ परिकल्पितौ यावत् द्विविध कल्पना विद्यते यस्मिन् काले उभौ भावौ निर्वर्तते तात्कालिक अवस्था परिनिष्पन्ना लक्षणा कथ्यते। परतंत्र परिकल्पितयोः मिश्रणं यदा समाप्नोति तदा परिनिष्पन्न अवस्था भवति। कल्पनया विना उपशमतः परमार्थ तत्त्वस्य प्रतीति कथमपि न भवति। आचार्य असंगः महायान सूत्रालंकारे सत्यस्य त्रिविध प्रकारस्य वर्णनम् अतीव सुंदर रूपेण करोत्। पुनः शून्यवादः दार्शनिक संप्रदायः सन्ति। माध्यमिक जनाः परमार्थ सत्यं शून्यम् इति नाम्ना कथयन्ति। शून्यवादस्य अपरः नाम माध्यमिक दर्शनम् एव अस्ति। अतः एव एषाम् आचार्याणां मतं शून्यवादस्य नाम्ना प्रसिद्धम् अस्ति। अस्य शून्यवादस्य तात्विक स्वरूपस्य निरूपणे विद्वत्सु सातिशयं वैमत्यम् उपलभ्यते। हीनयानि आचार्यै ब्राह्मण जैन विद्वद्भिश्च शून्य शब्दस्य अर्थः सर्वत्र सकल सत्तायाः निषेधो अभावः वा कृतः। परं माध्यमिक आचार्याणां मौलिक ग्रंथानाम् अनुशीलनेन अस्य अभिप्रायः नास्ति अभावः। कस्यचिदपि पदार्थस्य स्वरूपस्य निर्णये
चतुर्कोटीनां प्रयोगः संभाव्यते प्रतीयते अस्ति नास्ति तद उभयम् अस्ति नास्ति च उभयम् नोभयम् न च अस्ति न च नास्ति अस्ति नास्ति च अस्या द्विविध कल्पनायाः निषेधः एषां कोटीनां सम्बन्धः सांसारिक पदार्थे नास्ति परं परमार्थ मनोवाण्या अगोचरात् नितराम् अनिर्वाच्यो अस्ति चतुर्विध कोटीनां साहाय्येन तस्य निर्वचनं वर्णनं लक्षणं वा कथमपि न कर्तुं शक्यते सविशेष वस्तुनः निर्वचनं भवति निर्विशेष वस्तु कथमपि निर्वचनस्य विषय न भवितुं शक्नोति अस्मात् कारणात् अनिर्वचनीयत्वं सूचयितुं परम तत्त्वस्य शून्यभावः प्रयुज्यते परमार्थ चतुष्कोटयः विनिर्मुक्ताः सन्ति माध्यमिक कारिकायाम् उल्लिखितम् अस्ति न सन्नासन् न सदसन् चाप्य अनुभयात्मकं चतुष्कोट विनिर्मुक्तं तत्त्वं माध्यमिका विदुः शून्यस्य प्रयोगः विशिष्ट सिद्धान्तस्य सूचको अस्ति अस्य अपर नाम माध्यमिकः अस्ति शून्यवादानुसारं वस्तु न तु एकान्तिकं सत् अस्ति न च एकान्तिकम् असत् प्रत्युत तस्य स्वरूपं सद असतो मध्ये बिन्दौ एव निर्णीतं भवितुं शक्नोति यत् शून्य रूपमेव भविष्यति शून्य अभावो न यतः अभावस्य कल्पना सापेक्ष कल्पना अस्ति अभावो अपि भावम् अपेक्षते परन्तु शून्य भावः परमार्थस्य सूचकत्वात् स्वयं एव निरपेक्षो अस्ति अतः निरपेक्षत्वात् शून्यम् अभावः न स्वीकर्तुं शक्यते आध्यात्मिक मध्यम मार्गस्य प्रतिष्ठापकत्वात् अस्य दर्शनस्य नाम माध्यमिकम् इति निगद्यते जगतः सकल पदार्थानां पश्चात् किमपि नित्य वस्तु यथा आत्मा द्रव्य न विद्यते प्रत्युत तानि निरालम्बनानि निस्वभावानि च सन्ति अस्यैव ज्ञानं शून्य भावस्य ज्ञानम् अस्ति हीनयानिनां मतानुसारं मोक्षः कर्म क्लेशयोः क्षयात् संपद्यते परन्तु मोक्षोपयोगी साधनानाम् अन्वेषणे विरामः नोचितः कर्म क्लेशयोः सत्ता कर्म क्लेशयोः सत्ता संकल्पनानां शुभ संकल्पात् रागः अशुभ संकल्पात् विपाक संकल्पात् मोह उदेति अतएव सूत्रे भगवतः बुद्धस्य गाथा अस्ति गह कारक दिट्ठो असि पुनः गेहं न काहसि अर्थात हे कामः अहं तव मूलं जानामि तव मूलं संकल्पितो अस्ति अद्यहं तव संकल्पं न करिष्यामि यस्मात् तदुत्पत्ति न भविष्यति संकल्पस्य कारणं प्रपंचो अस्ति प्रपंचस्य अर्थो अस्ति ज्ञानं ज्ञेयं वाच्यं वाचिकः घटं पटं स्त्री पुरुषः लाभालाभ सुखं दुःखं प्रभृति विचाराः अस्य प्रपंचस्य निरोधः शून्य भावः सर्वधर्म नैरात्म्य ज्ञाने भवति अतः शून्य भावः मोक्षोपयोगी अस्ति वस्तुनः उपलब्धौ प्रपंचस्य जन्म अस्ति तदुपरान्तं संकल्पै कर्म क्लेशो उत्पद्यन्ते यस्मात् प्राणी संसारस्य आवागमने भ्रमति परम वस्तुनः अनुपलब्धौ सकलार्थानां मूल प्रपंचस्य जन्म एव न भवति इत्थमेव शून्य भावस्य ज्ञानेन योगी निर्वाणं प्राप्नोति अतएव सकल प्रपंचै निवृत्तिः शून्यमेव निर्वाणम् अस्ति अस्मात् कारणात् नागार्जुनेन शून्यम् आध्यात्मिक भावाय कियत् महत्त्वं प्रदत्तम् कर्म क्लेश क्षयान् मोक्षः कर्म क्लेशः विकल्पतः ते प्रपंचात् प्रपंचस्तु शून्यतायां निरुध्यते अपर प्रत्ययं शान्तं प्रपंचैर प्रपंचितं निर्विकल्पं
अनानार्थम एतत् तत्त्वस्य लक्षणम् शून्यस्य लक्षणानि इत्थं दातुं पारयामः। इदम् अपर प्रत्ययं नास्ति, अर्थात एकेन प्राण अपरस्य उपदेष्टुं न शक्यते। प्राणी अस्य तत्त्वस्य अनुभूतिं स्वयमेव कुर्यात्। इदं शान्तम् अर्थात स्वभावरहितम् अस्ति। इदं प्रपञ्चै कदापि प्रपञ्चितं न भवति। अत्र प्रपञ्चस्य अर्थो अस्ति शब्दः, यतः स अर्थस्य प्रपञ्चं करोति। शून्य अर्थस्य प्रतिपादनं केनचिदपि शब्देन कर्तुं न शक्यते। अतएव इदम् अशब्दम् अनक्षर तत्त्वं च कथ्यते। इदं निर्विकल्पं, विकल्पस्य अर्थो अस्ति चित्त प्रचारः, अर्थात चित्तस्य चलनं, चित्तस्य व्यापारो वा। शून्यत्वं चित्त व्यापारस्य अंतर्गतं नागच्छति। अतएव सूत्रकारस्य कथनम् अस्ति, यस्मिन् परमार्थ सत्ये ज्ञानस्य प्रचारः नास्ति तत्र अक्षर प्रचारः कथं भविष्यति। अर्थात इदं तत्त्वम् अज्ञेयम् अशब्दं चास्ति। इदम् अनानार्थम् अर्थात नानार्थै विरहितम् अस्ति। यस्य विषये धर्माणाम् उत्पत्ति मन्यते तद् वस्तु नानार्थं भवति। अतएव इदं तत्त्वं नानार्थं रहितम् अस्ति। यथा अस्य तत्त्वस्य प्रतिपादनं नागार्जुनः करोति। प्रकारोऽयं प्रकार निषेधात्मक भवेत्, परंतु शून्य तत्त्वम् अभावात्मक कथमपि नास्ति। जगतः मूले विद्यमानो अयं भाव पदार्थ एव अस्ति। शून्यतायाम् एव प्रतीत समुत्पादो अस्ति। यह प्रतीत समुत्पादः शून्यतां तां प्रचक्षमहे सा प्रज्ञप्ति रूपादाय प्रतिपत्तसैव मध्यमा। शून्यवादस्य निराकरणस्य निमित्तं पूर्वपक्षेण अनेकाः युक्तयः प्रदर्शिताः आसां विशिष्टं खण्डनं नागार्जुनेन स्वविग्रह व्यावर्तन्यां विस्तरेण कृतम्। आचार्यस्य प्रधानं लक्ष्यं तर्केण सह शून्यवादस्य विरोधिनां मुखच्छादनं क्रियते। पूर्वपक्ष एवम् अस्ति। वस्तुसारस्य निषेधः सम्यक् न, यतः यान् शब्दान् युक्त्या सह प्रयोक्ष्यति ते अपि शून्या असाराः एव भविष्यन्ति। यदि न तर्हि पूर्ववृत्तं यत् सकल वस्तूनि शून्यानि सन्ति असत्यं भविष्यति। शून्य भावं साधयितुं प्रमाणस्य नितान्तम् अभावो अस्ति। सकल वस्तूनि यथार्थत्वेन मन्तव्यम्। यतः शुभाशुभं भेदं सर्वे स्वीकुर्वन्ति। असिद्ध वस्तुनः नाम न प्राप्यते, परं जगतः सकल पदार्थानां नाम लभ्यते। यथार्थ पदार्थस्य निषेधः युक्तियुक्तं न प्रतिषेध्यमपि सिद्धं न कर्तुं शक्यते। अस्य पक्षस्य खण्डनं नागार्जुनेन आभियुक्तिभिः सह इत्थं कृतम्। येषां प्रमाणानां भावानां यथार्थत्वं सिद्ध्यति तानि प्रमाणानि वयं कथमपि साधयितुं न शक्नुमः। यतः एतेषां दशायां तत् प्रमाणं न भूत्वा प्रमेयं भविष्यति, न तु प्रमाणम् अग्निवत् स्वात्म प्रकाशो वा भवति। प्रमेयस्य सिद्धि न भवितुं शक्यते। प्रमेयस्तु स्वसिद्धे परतन्त्रो अस्ति। स प्रमाणानां सिद्धि कथं करिष्यति। यदि करिष्यति तर्हि प्रमाणं भविष्यति, न तु प्रमेय भवितुं शक्यते। न अकस्मात् संयोगात् प्रमाणं सिद्ध्यितुं शक्यते। अतः प्रामाण्यवादे नागार्जुनस्य इदं सारगर्भितं मतमस्ति। नैव स्वतः प्रसिद्धिर्न न परस्परतः पर प्रमाणैर्वा न भवति, न च प्रमेयैर्न चाप्य अकस्मात् प्रमाणानां भावानां सत्यत्वं शून्य रूपत्वम् अस्ति। इदं शुभाशुभ भावानां विरुद्धं न। ऐसा भावना प्रतीत समुत्पादस्य कारणात् एव। यदि इदं न मन्यते, प्रत्युत शुभाशुभ भेदः स्वतः परमार्थ रूपेण मन्येत, तर्हि सः अचलः एक रसः च
तम ब्रह्मचर्यादीनाम् अनुष्ठानेन कथमपि परिवर्तितं न कर्तुं शक्यते। शून्यभूते सति नाम भवति। नाम्नः कल्पना स्वयं सद्भूता न भूत्वा असद्भूतास्ति। यह पदार्थ सत् स्थिरः अविकारी च भवेत् तस्यैव नाम भविष्यति। यत् असत् भविष्यति तस्य नाम न भविष्यति। इदं कल्पनां नितान्तं निस्सारम् अस्ति। इत्थं विग्रह व्यावर्तन्यां शून्यवादस्य मौलिक समर्थनम् अस्ति। प्रमाण विध्वंसने नागार्जुनेन प्रमाणवादः खंडितः, परन्तु इदं खंडनं परमार्थ दृष्ट्या कृतं। व्यवहारिक जीवने सर्वथा मननीयम् अस्ति। प्रमाणानां खंडनम् आचार्येण प्राबल्येन कृतं। यत् भूतकालिक शताब्दीषु इदं माध्यमिक मतं वस्तु स्थिति पोषकस्य स्थाने सर्वविध्वंसक नास्तिकवादः जातः। शून्यस्य यथार्थ स्वरूपस्य प्राप्तये महायान ग्रंथेषु शून्यस्य विविध प्रकाराणां विशद वर्णनं प्राप्यते। यस्य निर्वाणस्य उपलब्धे निमित्तं बोधिसत्त्वाय ज्ञातुं नितान्तम् आवश्यकम् अस्ति। शून्यस्य ज्ञानं बोधिसत्त्वस्य प्रज्ञासंभारस्य अंतर्गतं भवति। शून्यभावस्य 20 प्रकाराणाम् अध्ययनेन शून्यस्य विशालं व्यापकं च कल्पनाम् अस्माकं पुरः उपतिष्ठति। अस्य जगतः कश्चिदपि पदार्थः किंचिदपि कल्पनां काचिदपि धारणा एकान्ततः सत्यं न। अस्यैव तत्त्वस्य संक्षिप्तं प्रकाशनं शून्य शब्देन अभिभाज्यते। एवं प्रकारेण शून्यवादस्य विषये अत्र संक्षिप्तेन उक्तम्। वयं ज्ञातुं शक्यते भगवता बुद्धेन प्रवर्तितं बौद्ध दर्शनम् एकं दर्शनं न, अपितु दर्शनानां समूहो अस्ति। केषुचित् वृत्तेषु शब्दसाम्ये अपि अर्थभेदः अधिको अस्ति। विविध शाखोपशाखानां बौद्धविचाराणां चतुर्विभागेषु वर्गीकरणं क्रियते। तत्र वैभाषिकादि 4 दार्शनिक संप्रदायाः सन्ति। संक्षिप्ते कथयितुं शक्यते वैभाषिकः बाह्यार्थ प्रत्यक्षवादः मन्यते, स्वतान्त्रिकः बाह्यार्थ अनुमेयवादः, योगाचारः विज्ञानवादं स्वीकुर्वन्ति, माध्यमिकः शून्यवादिनः सन्ति। अयं श्रेणी विभाग सत्तायाः महत्वपूर्णं प्रश्नम् आदाय क्रियते। तत्र प्रथमं मतं तेषां दार्शनिकानाम् अस्ति ये बाह्याभ्यन्तर सकल धर्माणां स्वतंत्र सत्तां स्वीकुर्वन्ति। जगति बाह्यवस्तूनाम् अभ्यासः कथमपि न कर्तुं शक्यते। इत्थं बाह्यार्थ प्रत्यक्ष रूपेण यः सम्प्रदायः वर्तते सः वैभाषिक सम्प्रदायः। अस्यानन्तरं केचित् दार्शनिकाः अग्रे विचारयन् इदं कथयन्ति यत् बाह्यवस्तूनां वयं प्रत्यक्ष ज्ञानं कुर्मः इति। यदा सकल पदार्थः क्षणिकः तर्हि कस्यचित् वस्तुनः स्वरूपस्य प्रत्यक्ष ज्ञानं न सम्भाव्यते। प्रत्यक्ष ज्ञानोपरान्तं पदार्थानां नीलपीतादिक चित्रं चित्रपटे प्रतिबिम्बितं भवति। यथा दर्पणे प्रतिबिम्बं दृष्ट्वा बिम्बस्य सत्तां वयम् अनुभवामः, तथैव चित्रपटस्य एतै बिम्बै वयम् अनुभवामः। यत् बाह्यार्थसत्ता अवश्यमस्ति, अतः बाह्यार्थस्य सत्ता अनुमान प्रमाणेन एव ज्ञायते। अयं बौद्धानां द्वितीयो सम्प्रदायः वर्तते, स्वतान्त्रिक दर्शनम्। तृतीयं मतं विज्ञानवादो अस्ति। इदं मतं बाह्यार्थस्य सत्तां न स्वीकरोति। प्रतिबिम्बतः बिम्बसत्तायाः अनुमानम् एतेषां नाभीष्टम्। एतेषां दृष्टौ बाह्य जगत् भौतिक जगत् नितान्तं मिथ्या अस्ति। चित्तमेव एकमात्रं सद अस्ति। विज्ञप्ति एव सत् अस्ति। विज्ञप्ति मात्रता प्रकरणे उक्तम् अस्ति विज्ञप्ति मात्रमेवेद मसद अर्थावभासनात् यद्वत्तैम्रिकस्यासत् केशोनृकादि दर्शनम्। एवं नाना प्रकाराणाम् आभासः वयं जगतः नाम्ना कुर्मः। चित्तमेव विज्ञानम् इति उच्यते। इदं मतं विज्ञानवादिनां मतमस्ति। सत्ताविषयकं चतुर्थमतं तदस्ति यत् चित्तस्यापि सत्ता न स्वीकरोति।
चित्तस्य खंडनं कुर्वन्ति। यथा बाह्यार्थ असत इति अस्ति तथैव विज्ञानमपि असत एव, शून्यमेव परमार्थः। जगतः सत्ता व्यवहारिकी अस्ति, शून्यस्य सत्ता पारमार्थिकी। अस्य मतस्य अनुयायी शून्यवादी माध्यमिको वा उच्यते। स्थूलात् सूक्ष्म तत्त्वं प्रति अनुगामिनः चतस्रः एव श्रेण्यः विभक्तुं शक्यते। अतः उक्तमस्ति मुख्यो माध्यमिको विवर्तमखिलं शून्यस्य मेने जगत्, योगाचार मते तु सन्ति मत्यस्तासां विवर्तोऽखिलः। अर्थो अस्ति क्षणिकस्तु सानुमितो बोधयेत सौतांत्रिकः, प्रत्यक्षं क्षणभंगुरं च सकलं वैभासिको भासते। एतेषु वैभासिकः संसार सत्यः निर्वाण सत्यम इति मन्यते, स्वतांत्रिकः संसार सत्यः निर्वाणम असत्यम इति मन्यते, योगाचारः संसार सत्यम निर्वाण सत्यम इति मन्यते, माध्यमिकः संसार सत्यम निर्वाण सत्यम इति प्रकारेण स्वीकुर्वन्ति। एवं प्रकारेण अत्र बौद्ध दर्शनस्य चतुर्षु संप्रदायेषु अत्र संक्षिप्त रूपेण चर्चा कृताः। इदानीम् अहं विरमामि। धन्यवादः। बहुत सुंदर, बहुत सुंदर। एकदम तात्विकं तथ्यमेव उपस्थापितवन्तः आचार्याः। अस्तु, प्रशांत कुमार मल्ल सर अग्रे सारय। अस्तु, तर्हि अस्माकम् आधारपुरुषाः प्रदीप कुमार द्विवेदिनः सरलया सुरभाषया अत्र विषयोपस्थापनं कृतवन्तः। मन्ये अत्र ये सर्वे छात्राः सन्ति, मार्गनिर्देशकाः सन्ति, तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। आदौ तत्र बौद्धदर्शनस्य के विभागाः सन्ति, तत्र हीनजान महाजान इत्यादिकं विभागादिकम् आलोच्य तत्र माध्यमिक योगाचार सौतान्त्रिक वैभाषिक इति नाम्ना ये चत्वारः सम्प्रदायाः सन्ति तस्मिन् विषये ते सम्यक् आलोचितवन्तः। तत्र वैभाषिक दर्शनस्य काश्मीरीय शाखा विषये वा काश्मीर प्रदेशे वैभाषिक दर्शनस्य यत् प्रचलनं तस्मिन् विषये अपि ते आलोचितवन्तः। वैभाषिकाः कथं बाह्यार्थवादिनः एवं प्रकारेण प्रत्यक्षं त्रिविधम् इति ते अत्र उपस्थापितवन्तः। अनन्तरं सौतान्त्रिक भवति द्वितीय शतके अस्य आविर्भावः। सूत्रपिटकस्य प्रमाणस्य सूत्रपिटकस्य प्रामाण्यं स्वीकुर्वन्ति, अतः माने अस्य सम्प्रदायस्य नाम सौतान्त्रिकम् अभवत्। पुनश्च तत्र कुमारलात अस्य प्रवर्तकः, भदन्त, वसुबन्धु इत्यादयः ये प्रमुखाः आचार्याः अस्य सम्प्रदायस्य अस्मिन् विषये अपि ते सम्यक् आलोचितवन्तः। सौतान्त्रिकस्य वैशिष्ट्यं किं किं वर्तते, यथा परमाणुवाद वर्तते, अस्मिन् विषये ते सम्यक् अत्र उपस्थापितवन्तः। योगाचारः विज्ञानवादस्य अपरनाम। असंगस्य तत्र योगाचारत्वेन अर्थात् योगम् आचारत्वेन एते स्वीकुर्वन्ति इति हेतोः अस्य सम्प्रदायस्य नामकरणं योगाचारः। बाह्यार्थशून्यत्वम् अङ्गीकुर्वन्ति। तत्र त्रीणि मुख्यसूत्राणि ते उपस्थापितवन्तः। अत्र प्रतीत्य समुत्पाद अस्य सम्प्रदायस्य मूलाधारः। एवं प्रकारेण माध्यमिकाः शून्यवादिनः नामकरणस्य तात्पर्यं वैशिष्ट्यम् अस्मिन् विषये ते सम्यक् उपस्थापितवन्तः। यथा अस्माकं प्रदीप कुमार द्विवेदिनः तत्र बौद्धदर्शनस्य वैशिष्ट्यं, तस्य विभागः, तस्य नामकरणं, प्रमाणम् इत्यादि विषये यथा अत्र उपस्थापितवन्तः। मन्ये अत्र ये बौद्धदर्शनादिकं नीत्वा कार्यं कर्तुम् इच्छन्ति, गवेषणं कर्तुम् इच्छन्ति, तेषां कृते अयं विषयः महान् लाभदायक भविष्यति इति हेतोः व्यासश्री परिवार पक्षतः प्रदीप कुमार द्विवेदिनां कृते अहं साधुवादं कृतज्ञतां
विनिवेदयामि। तर्हि अद्य अस्माभिः सह बहवः विद्वांसः बहवः शोधछात्राः अत्र संयोजिताः सन्ति। रायगंज विश्वविद्यालयतः अतनु आढ्य महोदयः, अतनु बंदोपाध्याय महोदयः, तत्र चंदन महांती महोदयः, देवव्रत बेरा, गंगाधर मेहर विश्वविद्यालयतः डॉक्टर सुनील इदई महोदयः, तत्र पश्चिमबंगतः सुनीता बर्मन महोदयः, फरीदा मोल्ला, कुलदीप कुमार महोदयः अत्र अस्माभिः सह संयोजिताः सन्ति। केरलतः सन्ति नारायण नंबूदिरी महोदयः, तत्र राणा प्रसाद आचार्य महोदयः, मातृकल्पः सावित्री सत्पथी महोदयः, पुनश्च अत्र अस्माकम् अस्य कार्यक्रमस्य ये भवन्ति निर्देशकाः उमाकान्त पण्डा महोदयः अत्र उपस्थिताः सन्ति। इति हेतोः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। पुनश्च आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि अहम् इदानीम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते कृपया अत्र उपस्थापयन्तु। धन्यवादाः आचार्यः प्रशांत कुमार महला महोदय। अत्र कुलदीप महोदयाः सन्ति। इमे तु जैनदर्शनस्य वरिष्ठाः अध्यापकाः भवन्ति लाल बहादुर शास्त्री केंद्रीय संस्कृत विश्वविद्यालयस्य। कुलदीप जी है ना, सुनते हैं? कुलदीप जी अस्तु। अहं तु चिन्तयामि जैनदर्शन मुररीकृत्य भवत्वा दर्शनशास्त्र मुररीकृत्य व्याख्यानं भविष्यति आगामिनि भानुवासरे। ते अपि प्रार्थिताः अस्माभिः, अस्माकं जानकीशरण महोदयः सोमनाथतः अवश्यमेव विषयं सूचयामः। इदानीं तु धन्यवादस्य कालः। पंडा महोदय संप्रार्थन्ते। हाँ, कुलदीप जी आ गए क्या? हाँ जी सर। अच्छा, कैसे हैं? ठीक है सर, आप सुनाइए। ना कुछ सुनाना नहीं, हम लोग थोड़ा जैन दर्शन के ऊपर सुनना चाहते हैं। हाँ, तो अगले संडे को थोड़ा प्रिपेयर हो जाइए। अभी तो वो कार्यशाला वगैरह चल रही है हमारे यहाँ। अच्छा अच्छा अच्छा। हाँ, मैं बता दूंगा आपको। ठीक है ठीक है ठीक है ठीक है ठीक है सर। अच्छा, तर्हि इदानीं तु अस्माभिः सम्प्रार्थन्ते पण्डा महोदयः एव शान्तिमन्त्रम् उपस्थापयन्तु। उमाकान्त पण्डा महोदय लेफ्ट। अस्तु, तर्हि वयं सर्वे मिलित्वा एव शान्तिमन्त्रम् उपस्थापयामः। नहीं, हमारे चौधरी जी हैं। ठीक है चौधरी जी, आज हाँ, पंडा महोदय समागता। उमाकांत पंडा महोदय। श्री गुरुभ्यो नमः। हरिः ओम। सर्वेभ्यो धन्यवाद। अधुना अहम शांति पाठ। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। अस्तु, उद्घाटयन्तु शान्तिमन्त्रं। वयं तावत् विश्वकल्याणार्थमेव प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु भद्राणि पश्यन्तु जयतु भारतम, जयतु संस्कृतम, जयतु अनुसंधानम, जयतु व्यासायनम। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः।
पुनर्मिलामः।